संक्रमणम् संक्रमणम् संस्कृत संक्रमणम् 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 संस्कृत संक्रमणम्। वंदे संस्कृत मातरम्। सर्वेभ्यः सुप्रभातम्। स्वस्ति श्री शार्वरी आश्वयुज बहुल अमावास्यायाः शुक्रवासरस्य तदनु 20-द्विसहस्रवर्षस्य अक्टोबर् 30 दिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृतभारती तेलङ्गाना। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका जाह्नवी पुलवर्ति। वार्तासम्पादकः श्री सामल मोहनवर्यः। अद्यतनवार्ताः। करोना निवारक सूचिकागमनसमनन्तरमेव देशे प्रत्येकस्मै जनाय निष्पक्षपातेन पारदर्शकतया च प्रदास्यामः इति भारतप्रधानी श्रीमान् मोदीवर्यः समसूचयत्। एतदर्थं 28,000 शीतलसूचिकाकेन्द्राणि संस्थापयिष्यामः। निवारकसूचिकां कामयमानेभ्यः प्रथमं स्वनाम पञ्जीकरणाय अपि अन्तर्जालीयवेदिकायाः निर्माणं प्रचलति। करोना अतिव्याप्तिकारणात् प्रजाः इतोपि जागरूकतया व्यवहरेयुः इति च अकथयत्। भारते दिनदिनं पलाण्डुमूल्यम् अभिवर्ध्य 1 किलो परिमितस्य पलाण्डुमूल्यं 90 रूप्यकाणि अभवन्। अतः पलाण्डुमूल्यस्य नियन्त्रणाय भारतसर्वकारः आफ्घनिस्तान् देशात् 1 लक्ष टन् परिमितपलाण्डुक्रयणाय प्रयतते। एतेन क्रमशः पलाण्डुमूल्यम् अल्पं भवितुमर्हतीति केन्द्रकृषिशाखामन्त्री नरेन्द्रतोमरवर्यः समसूचयत्। भारतस्य अन्तरिक्षसंस्था इस्रो आगामि नवम्बर् 6 दिनाङ्के PSLV-C49 अग्नियानं सम्प्रेषणाय प्रयतते। एतेन सह स्वदेशी 3 कृत्रिम उपग्रहान् तथैव 10 विदेशी कृत्रिम उपग्रहान् आहत्य 13 कृत्रिम उपग्रहान् च एकवारमेव अन्तरिक्षे प्रावेशयितुं प्रयत्नं करोति। देहल्यां कालुष्यनिवारणार्थं केन्द्रसर्वकारेण प्रत्येकतया कालुष्यनिवारकमण्डली एका समायोजिता। एषा मण्डली देहलीं परितः विद्यमानराज्येषु अपि च कालुष्यनिवारणाय प्रयत्नं करिष्यति। आन्ध्रप्रदेशे नवम्बर् 13 दिनाङ्कारभ्य आरोग्यश्री पत्रकाधारेण प्रजाभ्यः सर्वजनपदेषु 2,000 व्याधिभ्यः उचितरूपेण चिकित्सां कारयितुं व्यवस्थां परिकल्पयिष्यामः। आगामि मासत्रये आन्ध्रप्रदेशस्य विविध 17 जनपदेषु नूतनवैद्यकलाशालानां निर्माणारम्भार्थं प्रयतिष्यामहे इति च ह्यः मुख्यमन्त्री श्रीमान् जगन्मोहन् रेड्डी वर्यः प्राकटयत्। तेलङ्गाना सर्वकारः विद्युता सञ्चाल्यमान वाहनानाम् उपयोगार्थं जनानां प्रोत्साहनाय प्रथम 2 लक्ष एलेक्ट्रिक् द्विचक्रिकानां 20,000 आटोयानानां 5,000 कार्यानानां 10,000 भारवाहनानां 500 एलेक्ट्रिक् लोकयानानां च निमित्तं पञ्जीकरणशुल्कं न स्वीकुर्मः। मार्गेषु ऊर्जापूरणाय केन्द्राणि अपि परिकल्पयिष्यामः इति च प्राकटयत्। अनतिकाले एव VRO जनानां समस्यां परिष्कुर्मः। तान् अन्यशाखानां रिक्तस्थानेषु योजयिष्यामः इति KCR महोदयः अकथयत्। कानिचन प्रसारमाध्यमानि एतेषां विषये दुष्प्रचारं कुर्वन्ति। तेषां वचनानि श्रुत्वा भीताः मा भवन्तु। उद्योगसङ्घैः सह वार्तां कृत्वा शीघ्रं निर्णयं स्वीकरिष्यामः इति च तेलङ्गाना मुख्यमन्त्री श्रीमान् कल्वकुण्ट्ल चन्द्रशेखर राव वर्यः समसूचयत्।
भूपञ्जीकरणस्य म्यूटेशन् प्रक्रियायाः च सरलीकरणाय विनिर्मितधरणी पोर्टल् ह्यः मुख्यमन्त्री केसीआर् वर्यः प्रारब्धवान्। एतावता एव राजस्व अधिकारिभ्यः शिक्षणं समापितवन्तः। आगामि नवम्बर् 2 दिनाङ्कारभ्य धरणी पोर्टल् माध्यमेन पञ्जीकरणाय अवकाशः भविष्यति इति वार्ताः। अद्यतनसुभाषितम्। आत्मोपमेषु भूतेषु समं पश्यति यः सदा सुखं वा यदि वा दुःखं स याति परमां गतिम्। अर्थात् सर्वविधकष्टसुखेषु यथा अहम् अनुभवामि तथा सर्वजीवाः अपि अनुभवन्ति। अर्थात् सर्वजीवाः अपि मम सदृशाः आत्मस्वरूपाः इति यः चिन्तयति सः उत्तमलोकान् प्राप्नोति। अस्तु, श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। संस्कृतस्य सेवनं संस्कृताय जीवनम्।